श्री गणेशाय नमः। श्री शनिस्तोत्रम्। ॐ अस्य श्री शनैश्चरस्तोत्रमन्त्रस्य दशरथ ऋषिः शनैश्चरो देवता ऋष्टुप्छन्दः शनैश्चरप्रीत्यर्थे जपे विनियोगः। दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिपिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरा किं पुरुषो नगेन्द्रा गन्धर्वविद्याधरपन्ननाग पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्या च ये कीटपतङ्गभृङ्गा पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशापुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवेमासगुडान्नदानै लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रे निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्म तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टः तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। रुष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारिग यजुषाममूर्ति तस्मै नमः श्रीरविनन्दनाय। शन्याष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रै पशुबान्धवे च पठेत्तु सौख्यं भूयुर्भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थपिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दश नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। इति श्री ब्रह्माण्डपुराणे शनैश्चरस्तोत्रसम्पूर्णम्। श्रीराहुस्तोत्रम्। राहुर्दानव मन्त्री च सिंहिका चित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजसुधापायी राकातिथ्यविलासुकः कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः बिन्धुतुदः सैहिकेयो
घोररूपो महाबलः ग्रहपीडाकरो दृष्टो रक्तनेत्रो महोदरः 25 नामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुस्तथा ददाति राहुस्तस्मै यः पठेत् श्रोत्रमुत्तमं सततं पठेति यस्तु जीवेद्वर्षशतं नरः अथ केतुस्तोत्रम् केतुः कालः कलिता धूम्रकेतुर्विवर्णकः लोककेतुर्महाकेतुः सर्वकेतुर्भयप्रदः रौद्रो रुद्रप्रियो रुद्रः क्रूरकर्मा सुगन्धृक् हलासस् धूमसङ्कासस् चित्रयज्ञोपवीतधृक् तारागणविमर्दो च जैमिनीयो ग्रहाधिपः 25 नामानि केतुर्यः सततं पठेत् तस्य नश्यन्ति बाधाश्च सर्वाः केतुप्रसादतः धनधान्यपशूनां च भवेद्वद्भिर्न संशयः। दशरथ उवाच कोढोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिपिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय सुरासुरा किं पुरुषो नगेन्द्रा गन्धर्वविद्याधरपन्ननाग पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय नरा नरेन्द्राः पशवो मृगेन्द्रा वन्या च ये कीटपतङ्गभृङ्गा पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशापुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय तिलैर्यवेमासगुडान्नदानै लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रे निजवासरे च तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्म तस्मै नमः श्रीरविनन्दनाय अन्यप्रदेशात् स्वगृहं प्रविष्टः तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय रुष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारिग यजुषाममूर्ति तस्मै नमः श्रीरविनन्दनाय शन्याष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रै पशुबान्धवे च पठेत्तु सौख्यं भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते कोणस्थपिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः
स्तुतः। एतानि 10 नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। इति श्री ब्रह्माण्डपुराणे शनैश्चरस्तोत्रसम्पूर्णम्। श्रीराहुस्तोत्रम्। राहुर्दानव मन्त्री च सिंहिका चित्तनन्दनः। अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः। रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः। ग्रहराजसुधापायी राकातिथ्यविलासुकः। कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः। बिन्धुतुदः सैंहिकेयो घोररूपो महाबलः। ग्रहपीडाकरो दृष्टो रक्तनेत्रो महोदरः। 25 नामानि स्मृत्वा राहुं सदा नरः। यः पठेन्महती पीडा तस्य नश्यति केवलम्। आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुस्तथा ददाति राहुस्तस्मै यः पठेत् स्तोत्रमुत्तमं। सततं पठेत् यस्तु जीवेद्वर्षशतं नरः। अथ केतुस्तोत्रम्। केतुः कालः कलियता धूम्रकेतुर्विवर्णकः। लोककेतुर्महाकेतुः सर्वकेतुर्भयप्रदः। रौद्रो रुद्रप्रियो रुद्रः क्रूरकर्मा सुगन्धृक्। हलासस् धूमसङ्कासस् चित्रयज्ञोपवीतधृक्। तारागणविमर्दो च जैमिनीयो ग्रहाधिपः। 25 नामानि केतुर्यः सततं पठेत् तस्य नश्यन्ति बाधाश्च सर्वाः केतुप्रसादतः। धनधान्यपशूनां च भवेद्वद्भिर्न संशयः। दशरथ उवाच कोढोऽन्तको रौद्रयमोऽथ बभ्रुः। कृष्णः शनिपिङ्गलमन्दशौरिः। नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरा किं पुरुषो नगेन्द्रा गन्धर्वविद्याधरपन्ननाग। पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्या च ये कीटपतङ्गभृङ्गा। पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशापुरपत्तनानि। पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैमासगुडान्नदानै लोहेन नीलाम्बरदानतो वा। प्रीणाति मन्त्रे निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां। यो योगिनां ध्यानगतोऽपि सूक्ष्म तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टः तदीयवारे स नरः सुखी स्यात्। गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय।
रुष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारिग यजुसाममूर्ति तस्मै नमः श्रीरविनन्दनाय शन्याष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रै पशुबान्धवे च पठेत्तु सौख्यं भूयुग्भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते कोणस्थपिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि 10 नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति इति श्री ब्रह्माण्डपुराणे शनैश्चरस्तोत्रसम्पूर्णम् श्रीराहुस्तोत्रम् राहुर्दानव मन्त्री च सिंहिका चित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजसुधापायी राकातिथ्यविलासुकः कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः बिन्दुतुदः सैहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दृष्टो रक्तनेत्रो महोदरः 25 नामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुस्तथा ददाति राहुस्तस्मै यः पठेत् श्रोत्रमुत्तमं सततं पठेत् यस्तु जीवेद्वर्षशतं नरः अथ केतुस्तोत्रम् केतुः कालः कलियता धूम्रकेतुर्विवर्णकः लोककेतुर्महाकेतुः सर्वकेतुर्भयप्रदः रौद्रो रुद्रप्रियो रुद्रः क्रूरकर्मा सुगन्धृक् हलासस् धूमसङ्कासस् चित्रयज्ञोपवीतधृक् तारागणविमर्दो च जैमिनीयो ग्रहाधिपः 25 नामानि केतुर्यः सततं पठेत् तस्य नश्यन्ति बाधाश्च सर्वाः केतुप्रसादतः धनधान्यपशूनां च भवेद्वद्भिर्न संशयः। दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिपिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय सुरासुरा किं पुरुषो नगेन्द्रा गन्धर्वविद्याधरपन्ननाग पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय नरा नरेन्द्राः पशवो मृगेन्द्रा वन्या च ये कीटपतङ्गभृङ्गा पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशापुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय तिलैर्यवेमासगुडान्नदानै
लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रे निजवासरे च तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्म तस्मै नमः श्रीरविनन्दनाय अन्यप्रदेशात् स्वगृहं प्रविष्टः तदीयवारे स नरः सुखी स्यात् गृहाद् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय रुष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारिग यजुषाममूर्ति तस्मै नमः श्रीरविनन्दनाय शन्याष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रै पशुबान्धवे च पठेत्तु सौख्यं भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते कोणस्थपिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि 10 नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति इति श्री ब्रह्माण्डपुराणे शनैश्चरस्तोत्रसम्पूर्णम् श्रीराहुस्तोत्रम् राहुर्दानव मन्त्री च सिंहिका चित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजसुधापायी राकातिथ्यविलासुकः कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः बिन्दुतुदः सैहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दृष्टो रक्तनेत्रो महोदरः 25 नामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुस्तथा ददाति राहुस्तस्मै यः पठेत् श्रोत्रमुत्तमं सततं पठेत् यस्तु जीवेद्वर्षशतं नरः अथ केतुस्तोत्रम् केतुः कालः कलिता धूम्रकेतुर्विवर्णकः लोककेतुर्महाकेतुः सर्वकेतुर्भयप्रदः रौद्रो रुद्रप्रियो रुद्रः क्रूरकर्मा सुगन्धृक् हलासधूमसङ्कासश्चित्रयज्ञोपवीतधृक् तारागणविमर्दो च जैमिनीयो ग्रहाधिपः 25 नामानि केतुर्यः सततं पठेत् तस्य नश्यन्ति बाधाश्च सर्वाः केतुप्रसादतः धनधान्यपशूनां च भवेद्वद्भिर्न संशयः। दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिपिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरा किं पुरुषो नगेन्द्रा गन्धर्वविद्याधरपन्ननाग पीड्यन्ति सर्वे विषमस्थितेन
तस्मै नमः श्रीरभिनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्या च ये कीटपतङ्गभृङ्गा पीड्यन्ति सर्वे विषमस्थितेन। तस्मै नमः श्रीरभिनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशापुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन। तस्मै नमः श्रीरभिनन्दनाय। तिलैर्यवेमासगुडान्नदानै लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रे निजवासरे च। तस्मै नमः श्रीरभिनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्म। तस्मै नमः श्रीरभिनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टः तदीयवारे स नरः सुखी स्यात्। गृहात् गतो यो न पुनः प्रयाति। तस्मै नमः श्रीरभिनन्दनाय। रुष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी। एकस्त्रिधारिगयजुषाममूर्ति। तस्मै नमः श्रीरभिनन्दनाय। शन्याष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रै पशुबान्धवे च पठेत्तु सौख्यं भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थपिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि 10 नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। इति श्री ब्रह्माण्डपुराणे शनैश्चरस्तोत्रसम्पूर्णम्। श्रीराहुस्तोत्रम्। राहुर्दानव मन्त्री च सिंहिका चित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः। रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः। ग्रहराजसुधापायी राकातिथ्यविलासुकः। कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः। बिन्धुतुदः सैंहिकेयो घोररूपो महाबलः। ग्रहपीडाकरो दृष्टो रक्तनेत्रो महोदरः। 25 नामानि स्मृत्वा राहुं सदा नरः। यः पठेन्महती पीडा तस्य नश्यति केवलम्। आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुस्तथा ददाति राहुस्तस्मै यः पठेत् श्रोत्रमुत्तमं। सततं पठेत् यस्तु जीवेद्वर्षशतं नरः। अथ केतुस्तोत्रम्। केतुः कालः कलिता धूम्रकेतुर्विवर्णकः। लोककेतुर्महाकेतुः सर्वकेतुर्भयप्रदः। रौद्रो रुद्रप्रियो रुद्रः क्रूरकर्मा सुगन्धृक्। हलासधूमसङ्कासश्चित्रयज्ञोपवीतधृक्। तारागणविमर्दो च जैमिनीयो ग्रहाधिपः।
पञ्चविंशतिनामानि केतुर्यः सततं पठेत् तस्य नश्यन्ति बाधाश्च सर्वाः केतुप्रसादतः धनधान्यपशूनां च भवेद्वद्भिर्न संशयः। दशरथ उवाच कोढोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिपिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरभिनन्दनाय। सुरासुरा किं पुरुषो नगेन्द्रा गन्धर्वविद्याधरपन्ननाग पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरभिनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्या च ये कीटपतङ्गभृङ्गा पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरभिनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशापुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरभिनन्दनाय। तिलैर्यवैमासगुडान्नदानै लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रे निजवासरे च तस्मै नमः श्रीरभिनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्म तस्मै नमः श्रीरभिनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टः तदीयवारे स नरः सुखी स्यात् गृहाद् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरभिनन्दनाय। रुष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारिग यजुषाममूर्ति तस्मै नमः श्रीरभिनन्दनाय। शन्याष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रै पशुबान्धवे च पठेत्तु सौख्यं भूयुभोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थपिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि 10 नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। इति श्री ब्रह्माण्डपुराणे शनैश्चरस्तोत्रसम्पूर्णम्। श्रीराहुस्तोत्रम्। राहुर्दानव मन्त्री च सिंहिका चित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजसुधापायी राकातिथ्यविलासुकः कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः बिन्धुतुदः सैंहिकेयो घोररूपो महाबलः
ग्रहपीडाकरो दृष्टो रक्तनेत्रो महोदरः। 25 स्मृत्वा राहुं सदा नरः। यः पठेन्महती पीडा तस्य नश्यति केवलम्। आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुस्तथा ददाति राहुस्तस्मै यः पठेत् श्रोत्रमुत्तमं। सततं पठेत् यस्तु जीवेद्वर्षशतं नरः। अथ केतुस्तोत्रम्। केतुः कालः कलिता धूम्रकेतुर्विवर्णकः। लोककेतुर्महाकेतुः सर्वकेतुर्भयप्रदः। रौद्रो रुद्रप्रियो रुद्रः क्रूरकर्मा सुगन्धृक्। हलासस् धूमसङ्कासश्चित्रयज्ञोपवीतधृक्। तारागणविमर्दो च जैमिनीयो ग्रहाधिपः। 25 केतुर्यः सततं पठेत् तस्य नश्यन्ति बाधाश्च सर्वाः केतुप्रसादतः। धनधान्यपशूनां च भवेद्वद्भिर्न संशयः। दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथ बभ्रुः। कृष्णः शनिपिङ्गलमन्दशौरिः। नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरा किं पुरुषो नगेन्द्रा गन्धर्वविद्याधरपन्ननाग। पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्या च ये कीटपतङ्गभृङ्गा। पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशापुरपत्तनानि। पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवेमासगुडान्नदानै लोहेन नीलाम्बरदानतो वा। प्रीणाति मन्त्रे निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां। यो योगिनां ध्यानगतोऽपि सूक्ष्म तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टः तदीयवारे स नरः सुखी स्यात्। गृहाद् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। रुष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी। एकस्त्रिधारिग यजुषाममूर्ति तस्मै नमः श्रीरविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रै पशुबान्धवे च। पठेत्तु सौख्यं भूयुभोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थपिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः। शौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः।
एतानि 10 नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति इति श्री ब्रह्माण्डपुराणे शनैश्चरस्तोत्रसम्पूर्णम्। श्रीराहुस्तोत्रम्। राहुर्दानव मन्त्री च सिंहिका चित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजसुधापायी राकातिथ्यविलासुकः कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः बिन्दुतुदः सैहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दृष्टो रक्तनेत्रो महोदरः 25 नामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुस्तथा ददाति राहुस्तस्मै यः पठेत् श्रोत्रमुत्तमं सततं पठेत् यस्तु जीवेद्वर्षशतं नरः। अथ केतुस्तोत्रम्। केतुः कालः कलिता धूम्रकेतुर्विवर्णकः लोककेतुर्महाकेतुः सर्वकेतुर्भयप्रदः रौद्रो रुद्रप्रियो रुद्रः क्रूरकर्मा सुगन्धृक् हलासस् धूमसङ्कासस् चित्रयज्ञोपवीतधृक् तारागणविमर्दो च जैमिनीयो ग्रहाधिपः 25 नामानि केतुर्यः सततं पठेत् तस्य नश्यन्ति बाधाश्च सर्वाः केतुप्रसादतः धनधान्यपशूनां च भवेद्वद्भिर्न संशयः।